तन्नो वादो मयो वादु भेगजन्तरमादा पृथिवी तद्विताद्यौः तद्ग्रावाणः सोमसुदोमयो भुवता तस्मिन् शृणुतं कृष्णायुवं मातमीशान जगदस्वरूपगर्भतिं धियं जिन्ववमसे उमहे वयं मा भूखानो यथा वेदसाम सद्विदे रक्षिता पायुरदब्धः स्वतये स्वस्ति न इन्द्रो वृधद्रवाः स्वस्ति नः भूखा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहत्सुवा मरुतः वृष्णिमातरः शुभं जावानो विदधे भुजगमयाग्निजिह्वा मनवः सूरचक्रधरो विश्वेनो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवाग्वं सतनु भिर्व्यसेमहि देवहितं जदायुः शतमिन्नु शरदो हन्ति देवा यद्रा नश्चक्राजरसन्तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मदयारीरिकदा युर्गन्धोः अदितिद्यौरतिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं मादेवः शान्ति अन्तरिक्षगुं शान्तिः पृथिवी शान्ति आपः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वभगवन् शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यदो यतः समीहसे ततो नो अभयं कुरु शरणः कुरु प्रजाभ्यो भयन्नः पशुभ्यः हरि ओं मा शान्तिः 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 सुशान्तिर्भवतु श्रीमन्महागणाधिपतये नमः श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः श्रीपुरन्दराभ्यां नमः तापजङ्गमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो